हरिः ओम श्री गुरुभ्यो नमः. These shlokas are recorded by separating the stanza word by word for easy learning. Please share your feedback in the comment. Kindly subscribe and share to others. Om Namo Bhagavate Vasudevaya. Om Namo Narayanaya. Sriman Narayaniam Dashakam 37 Shloka 9. Tavat Tvat Manasa Eva Tavat Tvat Manasa Eva Tavat Tvan Manasaiva Tavat Tvan Manasaiva Narada Munihi Proche Sa Bhojeshwaram Proche Sa Bhojeshwaram Tavat Tvan Manasaiva Narada Munihi प्रोचेस भोजेश्वरम् तावक्त्वन् मनसैव नारद मुनिः प्रोचेस भोजेश्वरम् यूयं ननु असुराः यूयं नन्वसुराः सुराः च यदवः सुराश्च यदवो जानासि किं न प्रभो जानासि किं न प्रभो यूयं नन्वसुराः सुराश्च यदवो जानासि किं न प्रभो यूयं नन्वसुराः सुराश्च यदवो जानासि किं न प्रभो मायावी स हरिः भवद्वधकृते मायावी स हरिर्भवद्वधकृते मायावी स हरिर्भवद्वधकृते भावी सुरप्रार्थनात् मायावी स हरिर्भवद्वधकृते भावी सुरप्रार्थनात् मायावी स हरिर्भवद्वधकृते भावी सुरप्रार्थनात् इति आकर्ण्य इत्याकर्ण्य यदून् अदूधुनत् असौ यदूनदूधुनदसौ शौरेः च सूनून् अहन् शौरेश्च सूनून् अहन् इत्याकर्ण्य यदूनदूधुनदसौ शौरेश्च सूनून् अहन् शौरेश्च सूनून् अहन् मायावी स हरिर्भवद्वधकृते भावी सुरप्रार्थनात् इत्याकर्ण्य यदूनदूधुनदसौ शौरेश्च सूनून् अहन् मायावी स हरिर्भवद्वधकृते भावी सुरप्रार्थनात् इत्याकर्ण्य यदूनदूधुनदसौ शौरेश्च सूनून् अहन् तावक्त्वन् मनसैव नारद मुनिः प्रोचेस भोजेश्वरम् यूयं नन्वसुराः सुराश्च यदवो जानासि किं न प्रभो मायावी स हरिर्भवद्वधकृते भावी सुरप्रार्थनात् इत्याकर्ण्य यदूनदूधुनदसौ शौरेश्च सूनून् अहन् तावक्त्वन्मनसैव नारद मुनिः प्रोचेस भोजेश्वरम् यूयं नन्वसुराः सुराश्च यदवो जानासि किं न प्रभो मायावी स हरिर्भवद्वधकृते भावी सुरप्रार्थनात् इत्याकर्ण्य यदूनदूधुनदसौ शौरेश्च सूनून् अहन् तावक्त्वन्मनसैव नारद मुनिः प्रोचेस भोजेश्वरम् यूयं नन्वसुराः सुराश्च यदवो जानासि किं न प्रभो मायावी स हरिर्भवद्वधकृते भावी सुरप्रार्थनात्
इत्याकर्ण्ययदूनदूधुनुदसौ शौरेश्च सूनूनहन् तावक्त्वन्मनसैव नारदमुनिः प्रोचे स भोजेश्वरम् यूयं नन्वसुराः सुराश्च यदवो जानासि किं न प्रभो मायावी स हरिर्भवद्वधकृते भावी सुरप्रार्थनात् इत्याकर्ण्ययदूनदूधुनदसौ शौरेश्च सूनूनहन्